वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। नमस्कारः। तत्पुरुषसमासं वयं पठितवन्तः। तत्पुरुषसमासः इत्युक्ते उत्तरपदं समासे पदद्वयं भवति इति जानीमः। उत्तरपदस्य यत्र प्रधानः भवति अर्थः सः तत्पुरुषसमासः। यथा अत्र अन्तिमम् उदाहरणं पश्यन्तु। युद्धे यः विशारदः युद्धविशारदः विशारदः निपुणः अस्ति सः कस्मिन् इत्युक्ते युद्धे सः युद्धविशारदः इति सप्तमी तत्पुरुषसमासः। अत्र युद्धशब्दस्य अर्थः प्रधानः अस्ति। विशारदः निपुणः कौशलवान् इत्यर्थः अस्ति। सः अर्जुनः भवितुमर्हति, भीमः भवितुमर्हति, सर्वेपि योद्धारः आगच्छन्ति। तर्हि युद्धविशारदः इति समासः सप्तमी तत्पुरुषसमासः। तत्पुरुषसमासस्यैव प्रथमं वयं प्रथमा तत्पुरुषतः सप्तमी तत्पुरुषपर्यन्तं सप्त उपभेदान् पठितवन्तः। कुत्र कुत्र सः समासः भवति इत्यपि पठितवन्तः। इदानीं कर्मधारयसमासः इति एकः समासः अस्ति। सः समासः तत्पुरुषस्यैव उपभेदः अस्ति। तत्पुरुषस्य भेदः इति कारणेन उत्तरपदस्य अर्थः अत्र प्रधानः भवति। तर्हि तस्य प्रमुखभेदाः कथं सन्ति इति वयं गतकक्षायां स्थूलरूपेण दृष्टवन्तः। अहं किञ्चित् मन्दं वदामि। कर्मधारे समासः। एतानि वाक्यानि परिशीलयत। भाण्डे उष्णोदकम् अस्ति। भाण्डे किमस्ति? उदकमस्ति। तत् कीदृशम् उदकम्? उष्णम् उदकं। नाम उदकस्य विशेषणमस्ति उष्णता। शीतोदकम्, उष्णोदकं, सामान्योदकम् एतानि पदानि उदकस्य विशेषणसहितपदानि सन्ति। उष्णं नास्ति भाण्डे, उदकमस्ति। उदकस्य सः एकः गुणः विशेषणमस्ति उष्णता, शीतता इत्यादयः गुणाः। तर्हि प्रथमम् उदाहरणम् उष्णोदकम् इति पदम् उदकं बोधयति, तस्य गुणम् उष्णं च बोधयति। तद्वयमपि एकत्रैव अस्ति। तद् अपि पठितवन्तः। समानाधिकरणं व्यधिकरणम् इति भवति। विशेषणविशेषभावस्य किं भवति? समानाधिकरण्यं। नाम उदकत्वम्, उदकम् इति गुणः कुत्र अस्ति? उदके अस्ति। उष्णता कुत्र अस्ति? उष्णे अस्ति। उष्णता उष्णे अस्ति वा उदके अस्ति? उदके अस्ति। उदके अस्ति। उष्णमिति पृथक् नास्ति। पृथक् वयं द्रष्टुं न शक्नुमः। यथा श्वेतसुधाखण्डः। सुधाखण्डः इत्युक्ते सुधाखण्डः, चाक्पीस् इति वयं वदामः। श्वेतः इति गुणः कुत्र अस्ति? सुधाखण्डे। पृथक् वयं श्वेतत्वं दर्शयितुं शक्नुमः। सुधाखण्डानि श्वेतगुणानि वेर् चेत् शक्नुमः? नास्ति। एवम् उन्नतः पुरुषः, उन्नतपुरुषः, स्थूलः छात्रः, एतेषु सर्वेपि गुणाः ये सन्ति, गुण आधारः यः अस्ति तद् विशेष्यम् एव बोधयन्ति, तस्य कञ्चन गुणं बोधयन्ति। अतः अत्र समानाधिकरण्यं, समानाधिकरणम् अस्ति। अधिकरणं नाम आधारः। तत् समानमस्ति। कस्य? विशेषणस्यापि समानं भवति, विशेषस्यापि समानं भवति। तयोः द्वयोः पदयोः समानविभक्तिः इत्यपि वयं नियमं पठितवन्तः। इदानीम् अग्रे द्वितीयम् उदाहरणं। मेघश्यामः श्रीकृष्णः सर्वेषां प्रियः। कृष्णः सर्वेषां प्रियः अस्ति। सः कीदृशः अस्ति कृष्णः? कृष्णस्य पुनः विशेषणमस्ति तद् श्यामः। सम्यक् गायत्री महोदय। पुनः
सः श्यामवर्णः नलुपु रङ्गु पुनः भिन्नतया भवति। मेघस्य श्यामवर्णः, केशस्य श्यामवर्णः, अन्धकारस्य श्यामः, एवं श्यामवर्णस्यापि भिन्नभिन्नश्यामवर्णाः भवन्ति। अत्र मेघः इव श्यामः, मेघमु वले नल्लनिवाडु। अत्र मेघः इति शब्दः श्याम इति विशेषणपदस्य उपमानमस्ति। अत्र समासः मेघश्याम इति द्वयोः पदयोः एव अस्ति। समासः मेघश्यामः इति पदद्वयस्य अस्ति, श्रीकृष्णेन सह सम्बन्धः नास्ति। श्याम इति पदस्य मेघ इति विशेषणं नास्ति, उपमानं, पोलिका। మేఘము వలె నల్లనివాడు, చంద్రుని వంటి ముఖము ఇత్యాది ఉపమానాన్ని వయం పశ్యామः, పోలికలు, తులన, తద్భవతి ఉపమానం। అత్ర మేఘ ఇది ఉపమానం, శ్యామः ఇది ఉపమేయం। అంటే దేన్నైతే మనం పోలుస్తామో అది ఉపమేయం, దేనితో పోలుస్తామో అది ఉపమానం, ఉదాహరణ అన్నమాట। తర్హి అత్ర మేఘः इव श्यामः इति पदे मेघम् उपमानं पूर्वमस्ति, अतः एतस्य नाम उपमानपूर्वपदकर्मधारयः। तृतीयम् उदाहरणं पश्यन्तु, पुरुषसिंहः। सः पुरुषः अस्ति, सः कीदृशः पुरुषः अस्ति इत्युक्ते पुरुषः सिंहः इव अस्ति, पराक्रमी अस्ति, गंभीरः अस्ति, धैर्यवान् अस्ति इत्यादयः गुणाः, सिंहस्य ये गुणाः सन्ति ते गुणाः पुरुषेऽपि सन्ति। अतः पुरुषः एव अस्ति अत्र अर्थः, किन्तु सिंहशब्देन सह उपमानम् अत्र योजितमस्ति। अतः उपमान उत्तरपदकर्मधारयः, एषः अपि कर्मधारयः, किन्तु उपमान उत्तरपदकर्मधारयः। अत्र पुरुषशब्दस्य अर्थः प्रधानः भवति, कर्मधारये समासे एतत् किञ्चित् विशेषणमस्ति। अनन्तरं पुरुषसिंहः चन्द्रशेखराजादः देशाय प्राणान् अर्पितवान्। चतुर्थम् उदाहरणं, विद्याधनं सर्वधनप्रधानं। विद्या एव धनं, तस्य समीपे सुवर्णं रजतम् इत्यादि धनं नास्ति, డబ్బులు ఏమి లేవు, అతని దగ్గర ఉన్న డబ్బు ఏమిటంటే విద్యా ఏవ ధనం ఇది। అత్ర సమాసస్య నామ అస్తి పునః విస్మృతः, किमस्ति? अवधारणपूर्वपदकर्मधारयः इति वदन्ति। नाम उत्तरपदं यदस्ति तस्य पूर्वपदम् अवधारणां करोति। धनमस्ति, किं तद्धनं? विद्या एव धनं। అతని దగ్గర ఉన్నదంటే జ్ఞానం అనేటువంటిదే డబ్బులు, అతని దగ్గర వేరే డబ్బు లేదు అనే కన్నా అతని దగ్గర ఉన్న సంపత్తి ఏమిటి? జ్ఞానము। విద్యా ఏవ ధనం, విద్యాధనం ఇది అవధారణ పూర్వపద కర్మధారయः। విద్యా ఇది పూర్వపదం, ధనం బోధయతి। తత్ కీదృశం ధనం ఇత్యుక్తే విద్యా ఏవ తస్య సమీపే విద్యమానం ధనం, సంపత్తిः ఇత్యర్థः। అగ్రే అస్తి హిమాలయ पर्वतः। संभावना पूर्वपद कर्मधारयः इति उच्यते। संभावना इति हिमालयः इति पर्वतः, तिरुपति इति नगरं, तिरुपति नगरम् इति वयं वदामः, तत् किं? तिरुपतिः इति नगरं। नलन्दा इति विश्वविद्यालयः, नलन्दा विश्वविद्यालयः। राष्ट्रीय संस्कृत विश्वविद्यालयः, राष्ट्रीय संस्कृतम् इति यस्य नाम आसीत् सः विश्वविद्यालयः राष्ट्रीय संस्कृत विश्वविद्यालयः। संस्कृतभारती संस्था इति वयं वदामः, संस्कृतभारती इति संस्था। नामानि तु साक्षात् वयं वक्तुं शक्नुमः, रामः, कृष्णः इत्यादिकं। तत्र संभावना पूर्वपदकर्मधारय समासः इति प्रमुखसमासाः सन्ति कर्मधारय समासे। एतेषां विग्रहवाक्यम् उक्तवान् एव अस्मि, पुनः वदामि। उष्णोदकम्, उष्णम् उदकं। मेघः इव श्यामः, पुरुषः सिंहः इव, विद्या एव धनं, हिमालयः इति पर्वतः। एतानि सर्वाणि अपि
कर्मधारयसमासस्य उदाहरणानि कर्मधारयसमासः तत्पुरुषसमासस्य भेदः कर्मधारयसमासे पूर्वपदम् उत्तरपदं चापि प्रथमाविभक्त्यन्तं भवति अनन्तरं तत्र सप्तविभक्तयः पुनः भवन्ति एतत् पूर्वमपि उक्तवान् अव्ययीभावसमासमेकं विहाय समासानन्तरं सप्तविभक्तिरूपाणि सर्वेषां समासानां भवन्ति उष्णोदकम् अस्ति उष्णोदकेन स्नानं करोमि उष्णोदकाय धनं ददामि उष्णोदकस्य निमित्तं వేడినీళ్ళ కోసం డబ్బులు ఇచ్చాను ఇత్యాది చతుర్థి ఉష్ణోదకాత్ కందుకం నిష్కాసయతు एवं सप्तविभक्तिषु समासानन्तरं पुनः विभक्तयः भवन्ति किन्तु विग्रहवाक्ये नाम समाससमये यथा युद्धे विशारदः इत्यत्र पूर्वपदं सप्तम्याम् उत्तरपदं प्रथमायाम् अस्ति अत्र तथा न भवति पदद्वयमपि प्रथमाविभक्तौ एव भवति सः समासः अस्ति कर्मधारयसमासः इदानीम् एतावत्पर्यन्तं यत् पठितवन्तः तत्र कस्यापि प्रश्नः अस्ति महोदय कर्मधारय ना इत्यस्य नामे कोऽपि विशेषः नास्ति नास्ति तथा पूर्वम् आरभ्य तन्नाम किम् न तथा विशेष अर्थ नाम कतिचन शब्दाः योगार्थाः इति वयं वदामः यथा पङ्कजं पङ्कात् जायते इति पङ्कजम् इति कतिचन रूढार्थाः यथा पाणिनेः पूर्वमेव समासप्रयोगः आसीत् तदानीम् एतानि नामानि आसन् तानि तथैव सः स्वीकृतवान् अस्ति अत्र विशेषः कोऽपि नास्ति धन्यवादः अस्तु महोदय एकस्य अनन्तरं कर्मधारयसमासे वदतु महोदय वदतु अनन्तरम् अहं वदामि न न भवती एव वदतु ओके ओके सम्भावनापूर्वपदकर्मधारय इति एकः विशेषः सम्भावना कर्मधारये उत्तरपदसम्भावना इति विषये अस्ति वा अन्यसमासः अस्ति अस्ति वा इति पृच्छति अथवा पूर्वपद न अस्ति वा इति पृच्छति न सामान्य तथा अवदतु नास्ति तथा नास्ति अच्छा धन्यवादः वैष्णवी भगिनी वदतु धन्यवादः महोदय स्वागतम् महोदय नमस्कारः महोदय अवधारणा इति वदति खलु महोदय उक्तवान् खलु महोदय विद्या एव धनं विद्या इति अवधारणा इत्युक्ते क्रमशः एकैकं नियमं पठामः तत्र आगच्छति अवश्यं सूचयिष्यामि इदानीं कर्मधारयसमासस्य उदाहरणानि दृष्टवन्तः एकैकं प्रभेदं तस्य पुनः अन्यानि उदाहरणानि अपि वयं पठामः प्रथमम् अस्ति विशेषणपूर्वपदकर्मधारयः विशेषणं पूर्वं भवति विशेषम् उत्तरपदं भवति नाम समासे पदद्वये पूर्वपदं विशेषणं गुणाः भवन्ति उत्तरपदं गुणवाचकं भवति यथा वयं दृष्टवन्तः उष्णोदकम् उष्णमिति गुणः उदकमिति तद् वाचकं पदं तद् यत्र अस्ति तद् आधारः अस्ति उष्ण शीत दीर्घ ह्रस्व श्वेत कृष्णादयः ये गुणवाचकशब्दाः विशेषणानि सन्ति तानि वयं जानीमः उन्नतः वामनः स्थूलः कृशः एतानि सर्वाणि अपि विशेषणानि सन्ति तानि वयं जानीमः यत्र पूर्वपदं विशेषणं भवति सः विशेषणपूर्वपदकर्मधारयसमासः दीर्घा रज्जुः पश्यन्तु उदाहरणं रज्जुः अस्ति सा कीदृशी अस्ति दीर्घा अस्ति समासानन्तरं दीर्घरज्जुः इति भवति अत्र किञ्चित् अवधातव्यं विशेषणविशेष्यभावे उत्तरपदमिति स्त्रीलिङ्गे भवति पूर्वपदमपि पुनः विग्रहवाक्ये स्त्रीलिङ्गे भवति समासानन्तरं पुंवद्भावं प्राप्नोति विशेषणं पुनः वदामि विशेषणं पुंवद्भावं नाम पुंलिङ्गविशेषणं यथा आसीत्
तथैव भवति। यदा दीर्घः दीर्घ इति पदं दीर्घ इति स्त्रीलिङ्गे पुंलिङ्गे दीर्घ इति तर्हि दीर्घरज्जुः इति भवति। तद्वदेव अन्यत्रापि सर्वत्रापि भवति। सुन्दरी नारी इति पदम् अत्र नारी इति स्त्रीलिङ्गे अस्ति, सुन्दरी इति तस्य विशेषणं भवति। समासानन्तरं सुन्दर नारी इति समासः भवति। तस्य नाम अस्ति पुंवद्भावः। एतत् केवलं विशेषणानामेव भवति। यथा उन्नता बालिका समासानन्तरं किं भवति? उन्नत बालिका उन्नत बालिका ह्रस्वः भवति। स्थूला छात्रा इति स्वीकुर्वन्तु अथवा स्थूला लेखनी समासानन्तरं किं भवति? स्थूललेखनी स्थूललेखनी। तस्य नाम अस्ति पुंवद्भावः। आवश्यकं चेत् लिखन्तु। पुंवद्भावः कस्य भवति? विशेषणस्य विशेषणस्य भवति। कदा भवति? विग्रहवाक्ये अनन्तरं समासे भवति। विग्रहवाक्ये न भवति। विग्रहवाक्ये यल्लिङ्गं यद्वचनं या च विभक्तिः इति यः विशेषणविशेष्यभावनियमः तदस्ति। दीर्घा रज्जुः विग्रहवाक्ये अस्ति। अनन्तरं समासे दीर्घरज्जुः इति भवति। अनन्तरम् उन्नतः पर्वतः अत्र विसर्गस्य लोपः इत्यादिकं वयं जानीमः एव। प्रथमाविभक्तिप्रत्ययानां लोपः भवति इति। अतः उन्नतः पर्वतः उन्नतपर्वतः। साधुः पुरुषः साधुपुरुषः। क्रूरः जन्तुः क्रूरजन्तुः। एवं तत्र विशेषणविशेषभावः भवति। एतत् विशेषणं सामान्यगुणवाचकमपि भवति, सर्वनामपदमपि भवितुम् अर्हति। ज्ञानार्थं वदन्नस्मि। तं बालकं तद्बालकं तत्पुस्तकं तद्वनम् इति समासे सः बालकः तं बालकम् इति पृथक् पृथक् पदं तद्बालकम् इत्यादि वयं सर्वनामपदेन सह अपि समासं कर्तुं शक्नुमः विशेषणविशेष्यभावे। यतः विशेषणं सर्वनामापि विशेषणविशेष्यभावं प्राप्नोति, गुणाः अपि विशेषणविशेष्यभावनियमम् आश्रयन्ते। अतः तत् पुस्तकं पृथक् पृथक् लिखति चेत् प्रथमाविभक्ति, योजयित्वा लिखति तर्हि तत्र सन्धिः अपि भवितुमर्हति, समासः अपि भवितुमर्हति प्रथमाविभक्तौ। द्वितीया तृतीयादिविभक्तिषु भेदः दृश्यते। अतः विशेषणपूर्वपदकर्मधारयः। अत्र कोऽपि प्रश्नः अस्ति कस्यापि? तत् पुस्तकम् इत्युक्ते तत् पुस्तकमेव खलु महोदय? समासानन्तरमपि तत्र सन्धिः न भवति। तत्तु पुस्तकं पृथक् पृथक् लिखति चेत् सामान्यं वाक्यं तद् मेलयित्वा लिखति। तत् पुस्तकं तत् पुस्तकेन तत् पुस्तकात् इति मिलित्वा लिखामः तर्हि तत् इति पदे विभक्तयः न भवन्ति। तत् समासयुक्तं पदम् इति स्वीकरणीयमस्ति। तद् विरलतया भवति, ज्ञानार्थं वदन्ति। विशेषणानि अपि भवन्ति। यथा उदाहरणार्थं अन्यदेकम् उदाहरणं वदामि। तद्ग्रन्थं पठामि इति वाक्यमस्ति एकं प्रसिद्धम्। अहं किं पठामि? ग्रन्थं पठामि। यदि समासः न कृतः चेत् किं वक्तव्यं? तं ग्रन्थं पठामि इति पृथक् पृथक् लेखनीयं। किन्तु तद्ग्रन्थम् इत्यपि भवति। तत् इति नपुंसकलिङ्गे अस्ति, ग्रन्थमिति द्वितीया विभक्ति पुंलिङ्गस्य अस्ति। किन्तु तद्ग्रन्थमिति कथमित्युक्ते तत्र कर्मधारयसमासः कृतः अस्ति इति भावः। स्पष्टं वा? आं महोदय, धन्यवादः महोदय। अस्तु। अत्र प्रातिपदिकम् आगच्छति खलु महोदय? तद् तत्र सर्वनामपदानां प्रातिपदिकम् आगच्छति। पुंलिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे अपि तत् सर्व इत्यादि पदानि भवन्ति। धन्यवादः महोदय। अग्रे द्वितीयः भेदः अस्ति उपमानपूर्वपदकर्मधारयः इति। अत्र उपमानं चन्द्रः
मेघः इत्यादीनि पदानि उपमानत्वेन प्रसिद्धानि। मुखमस्ति, अत्यन्तं प्रसन्नम् अस्ति। कथमस्ति? चन्द्रः इव प्रसन्नः अस्ति। मुखं कीदृशमस्ति? प्रसन्नमस्ति। केन सह तुलना अस्ति इति? यथा चन्द्रः प्रसन्नः भवति तथा मुखमपि प्रसन्नमस्ति। तर्हि चन्द्रुनिवले प्रसन्नमैनदि इत्यादीनि उपमानपदानि प्रसिद्धानि सन्ति। कानि? चन्द्रः, मेघः, पाषाणः, रायिवले गट्टिवाडु इति वयं वदामः, कठोरमैन वाडु। तर्हि कठोरस्य उपमानं रायि। पाषाणखण्डं यदा कठोरः भवति तथा। एवमेव वज्रम् इव, वज्रादपि कठोराणि इति वयं वदामः। कठोरस्य उपमानमस्ति वज्रमत्यन्तं कठोरं। तानि सर्वाणि उपमानपदानि प्रसिद्धानि। यत्र पूर्वपदम् उपमानं भवति, उत्तरपदं तद्वाचकं, तस्य आश्रयः यः अस्ति तद्भवति, तर्हि तत्र उपमानपूर्वपदकर्मधारयः। यथा सः मनोहरः अस्ति, विशालः अरण्यप्रान्तः अस्ति, अथवा प्रातःकालसमयः अस्ति, सूर्योदयसमयः मनोहरः अस्ति, अथवा कश्चन नायकः मनोहरः अस्ति, सुन्दरः अस्ति। तस्य तुलना कथं भवति? चन्द्रः इव मनोहरः। चन्द्रं, पूर्णिमचन्द्रं दृष्ट्वा अस्माकं सर्वेषां किं भवति? आनन्दः भवति, सन्तोषः भवति, शान्तता आगच्छति। तद्वत् एतस्य मुखदर्शनेनापि अस्माकं कृते शान्तता आगच्छति, आनन्दः आगच्छति, दुःखम् अपगच्छति। एते गुणाः चन्द्रेपि सन्ति, एतस्मिन्नपि सन्ति इति समानगुणाः भवन्ति। अक्कड उपमान उपमेयं పోలికలు జరుగుతుంది. అత చంద్రః ఇవ సహ మనోహరః, ఆకట్టుకునే స్వభావం కలిగిన. మనః హరతి ఇది మనోహరః, మనస్సుని ఆకర్షింపజేసేవాడు. ద్వితీయం సుందరం అస్తి, కస్యాః అపి ముఖం అథవా किमपि वस्तु अथवा कस्यापि चित्रमस्ति, यत्किमपि अस्ति तत् सुन्दरमस्ति. कीदृशं सुन्दरमस्ति इत्युक्ते अरविन्दं यदा सुन्दरं भवति तथा एतदपि सुन्दरमस्ति. अरविन्दम् इव सुन्दरं. कुसुमम् इव कोमलम्, अत्यन्तं कोमलं भवति. कथं कोमलं? यथा कुसुमं कोमलं भवति, कुसुमस्य स्पर्शनेन तस्य हानिः भवति, नलिगिपोवडम् अथवा मृदुत्वము కోల్పోతుందో, బాధ కలుగుతుందో, తథా కోమల స్వభావం యస్య అస్తి సహ కుసుమ కోమలం ఇది వయం వదామः. మేఘः ఇవ శ్యామः, నల్లనివాడు. కథం? మేఘः యథా శ్యామవర్ణే భవతి తాదృశ శ్యామవర్ణ, అటువంటి నలుపు రంగు కలిగినవాడు ఇత్యాదయः అర్థాः सन्ति. तर्हि एते सर्वेपि उपमान पूर्वपदं. पूर्वम् उपमानमस्ति, उत्तरम् उपमेयम् अस्ति. देनिनैते పోలుస్తామో అది ఉపమేయం, దేనితో పోలుస్తామో అది ఉపమానం. अतः उपमान पूर्वपद कर्मधारयः. इदानीं द्वितीयम् उदाहरणं पठामः. विपरीतम्. अत्र पूर्वपदम् उपमेयं भवति, देनैते పోలుస్తామో అది పూర్వపదం, దేనితో పోలుస్తామో అది उत्तरपदं. पुरुषव्याघ्रः, सः पुरुषः अस्ति, किन्तु कथं, कीदृशः पुरुषः सः? व्याघ्रसदृशः, पुलिलांटि मनिषि इत्यर्थः. नाम व्याघ्रस्य ये गुणाः सन्ति, गम्भीरादयः गुणाः तदस्मिन्नपि सन्ति. सः पुरुषव्याघ्रः, पुरुषसिंहः. नरः शार्दूलः इव, शार्दूलము వంటి मनिषि. पुरुषः ऋषभः इव, पुरुषः सः पुरुषः अस्ति, किन्तु कीदृशगुणवान् अस्ति इत्युक्ते ऋषभस्य ये गुणाः सन्ति ते गुणाः अत्र पुरुषे अपि सन्ति. अतः सः पुरुषऋषभः इत्यर्थः आगच्छति. एतेषु सर्वेषु उपमानम् उत्तरपदे अस्ति, पूर्वपदं
उपमेयमस्ति, अतः उपमान उत्तरपदकर्मधारयः इति समासस्य नाम। अत्र कोऽपि प्रश्नः अस्ति कस्यापि? महोदय, हा, उपमानपूर्वपद समासे हा, सा धर्मः वा गुणः वा द्योतते, किन्तु उपमानोत्तरपदसमासे एवं न द्योतते। कथं जानीमः? गुणाः एव अत्र द्योतन्ते। गुणाः यथा व्याघ्रस्य गुणाः के? कदाचित् हिंसा अपि भवितुमर्हति, कदाचित् धीरत्वं भवितुमर्हति, कदाचित् गाम्भीर्यं भवितुमर्हति। एवमेव कस्यापि पुरतः सा अवनमनं, ఎవరి దగ్గర కూడా తలకాయ దించుకునేటువంటి వ్యక్తిత్వం, एते सर्वेपि गुणाः व्याघ्रस्य गुणाः। सः यः कोऽपि भवतु, यथा शुनकः सर्वेषां पुरतः गत्वा अधः पतति भोजनार्थं, किन्तु व्याघ्रः तदा न पतति। सः व्याघ्रस्य कश्चन गुणविशेषः। तादृशगुणविशेषतावान् पुरुषः पुरुषव्याघ्रः। शार्दूलः इत्युक्ते व्याघ्रः एव। वृषभः इत्युक्ते वृषभं, एद्दु, आम्बोतु, तस्यापि ते एव गुणाः सन्ति। ते गुणाः गम्भीरस्य प्रदर्शकाः सन्ति। धर्मः न भवति अत्र। धर्मः इत्युक्ते शृङ्गाः, दन्ताः, एते धर्माः न भवन्ति, गुणाः। अन्यः कोऽपि प्रश्नः? महोदय, पुरुषसिंहः पुरुषव्याघ्रः भेदः कः महोदय द्वयोः मध्ये? भेदः नास्ति। सिंहस्य ये गुणाः सन्ति ते एव गुणाः अत्र। सिंहस्य के गुणाः? सिंहव्याघ्रयोः भेदः कः इति अस्माभिः ज्ञातव्यमस्ति, तेन तद् ज्ञायते। महोदय, पुरुषसिंहः पुरुषाणां सिंहः विग्रहवाक्यम् अपि न समीचीनं न, तथा न भवति वस्तुतः। पुरुषेषु सिंहः इति वदन्ति, पुरुषेषु पुरुषेषु सिंहः, किन्तु तत्र सिंहः इव इति वक्तव्यमेव अस्ति सः। अतः इव इति उपमानं, यतः पुरुषेषु सः सिंहः न भवति खलु, पुरुषः भिन्नः, सिंहः भिन्नः। तर्हि उपमानमेव तत्र योग्यमस्ति। पुरुषुలలో సింహము లాంటివాడు इत्येव वाक्यं। पुरुषुలలో సింహము इति वक्तुं वयं न शक्नुमः, यतः सिंहं यदि विशेषविशेषभावं प्राप्नोति सिंहशब्देन सह, सिंहस्य ये लक्षणानि सन्ति यानि चतुष्पादगमनं, हिंसा, केशाः इत्यादि लक्षणानि अपि अत्र अन्तर्भवन्ति। उपमानकारणेन ये गुणाः द्वयोः समानाः सन्ति ते एव स्वीक्रियन्ते, लक्षणानि अत्र नागच्छन्ति, धर्माः अत्र नागच्छन्ति। अतः कर्मधारयसमासः उपमान उत्तरपद अथवा उपमानपूर्वपदकर्मधारय अस्माभिः आश्रयणीयः। పురుషులలో సింహము లాంటివాడు, అక్కడ తెలుగులో పురుషులలో సింహము లాంటివాడు అని అనువాదం చేస్తాం కాబట్టి పురుషులలో సప్తమి విభక్తి వినపడుతూ ఉంటుంది, సింహము లాంటివాడు ఉపమానం వినపడుతూనే ఉంటుంది। కింటు సంస్కృత విగ్రహ వాక్య దృష్ట్యా తత్ ఉచితం నాస్తి। పురుషేషు సింహः इति सिंह इव इति, पुरुषः सिंहः इव इत्येव अस्ति कर्मधारय समासस्य विग्रहवाक्यं। తెలుగులో ఈ విధమైన విగ్రహ వాక్యాలు ఉండడం వల్ల మనం ఆ భావనలో విగ్రహవాక్యం చెప్తున్నాం। తెలుగులో ఇలాగే చెప్తాం మనం, పురుషులలో సింహము లాంటివాడు, పురుషులలో సప్తమి విభక్తి आगच्छति, తెలుగు భాషాयाम् अस्ति। अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? अस्तु, अग्रे अवधारणपूर्वपदकर्मधारयः। अवधारणा इत्युक्ते निश्चयः। अवधारणशब्दस्य अर्थः कः? निश्चयः। तिरुपतिनगरं, तिरुपतिः इति तिरुपति अने पेरु कलिगिनटुवंटि नगरमु, अत्र नगरस्य नाम निश्चयकरणं भवति तिरुपतिः। धनस्य निश्चयः भवति विद्या एव धनं, विद्या मात्रमे धनमु इति निश्चयः अत्र भवति। अतः अवधारणा शब्दस्य अर्थः अस्ति निश्चयः। यत्र वयं निश्चयं कुर्मः तत्र
अवधारणा पूर्वपदकर्मधारयः इति भवति। यत्र अवधारणा इत्यर्थः प्रतीयते, अवधारणा नाम निश्चयः, सः अवधारणापूर्वपदकर्मधारयः। अवधारणार्थं द्योतयितुं विग्रहवाक्ये पूर्वपदात् परं एव इति शब्दं वयं योजयामः। विद्या एव धनम्, अन्यद्धनं नास्ति, तस्य समीपे विद्यमानं धनं विद्या एव। धनं तस्य समीपे अस्ति, तपः एव। गुरुदेवः इत्युक्ते गुरुः एव देवः, गुरुदेवः। मम दृष्ट्या देवः कः अस्ति? गुरुः एव। अन्ये सर्वेपि सामान्याः, नाम अत्र विद्यमाने मम बुद्ध्या देवः, देवतुल्यः अथवा देवः कः अस्ति इत्युक्ते गुरुः एव। गुरुవునే దేవుడిగా భావించడం ఇత్యర్థः। జ్ఞానం ఏవ సంపత్తి, యథా విద్యాధనమస్తి తథైవ జ్ఞానం ఏవ సంపత్తిः इति भवति। अत्र तिरुपति इति नगरम् अहं प्रमादात् उक्तवान्। एव इति अवधारणपूर्वपदकर्मधारयः। वैष्णवी भगिनी स्पष्टम् अभवत्? आं महोदय, धन्यवादः महोदय। अनन्तरं पुनः प्रश्नं करोमि। सम्भावनापूर्वपदकर्मधारयः, यत्र पूर्वपदं विशेषणं भवति तच्च संज्ञापदमेव भवति। विशेषणं नाम गुणाः भवन्ति, उन्नतः, स्थूलः, कृशः इत्यादि गुणवाचकशब्दाः। किन्तु अत्र विशेषणं संज्ञा नामपदं भवति। अयोध्या, दुष्यन्तः, दशरथः एतानि नामवाचकानि। किन्तु नगरी इत्यस्य विशेषणं, नृपः इत्यस्य विशेषणं, वृक्षः इत्यस्य विशेषणत्वेन अत्र प्रयोगः अस्ति। नामवाचकानि एव उत्तरपदस्य विशेषणत्वेन प्रयोगः अत्र अस्ति। नाम विशेष्यस्य उत्तरपदस्य इदं नाम इति प्रतिपादयितुम् अत्र सम्भावना पूर्वपदकर्मधारयः इति उच्यते। अत्र विग्रहवाक्ये पूर्वपदानन्तरम् इति पदम् उच्यते। अयोध्या इति नगरी, अयोध्या अनेटुवंटि नगरमु इत्यर्थे अयोध्यानगरी इति समासः। सः समासः सम्भावना पूर्वपदकर्मधारयः। अत्र पुंवद्भावः न भवति इति स्मर्तव्यम्। अयोध्यानगरी, विजयवाडानगरं, काशीनगरं, यतः एतानि यथा किं वदामः, स्थूलः, स्थूला, स्थूलमिति त्रीणि पदानि पुंलिङ्गात् स्त्रीलिङ्गे परिवर्तितानि सन्ति, तथा न सन्ति। पुनः वदनस्मि। उन्नतः, उन्नता, उन्नतः इति पुं शब्दः स्त्रीलिङ्गविशेषणे उन्नता इति परिवर्तयामः। स्थूलः, स्थूला इति वयं परिवर्तयामः। किन्तु अयोध्या इति पदं नाम एव स्त्रीलिङ्गपदमस्ति। अत्र पुनः पुंवद्भावः इति विषयः नास्ति। पुंवद्भावः इति कुत्र? पुंलिङ्गपदं यत्र स्त्रीलिङ्गपदं प्रभवति, पुनः समासानन्तरं पुंलिङ्गरूपं प्राप्नोति। पुंवत् रूपं पुंवद्भावः। पुनः वदन्स्मि। पुंवद्भावः विशेषणविशेष्यभावकर्मधारये समासे एव वदति, विशेषणपूर्वपदकर्मधारये भवति। कारणं तत्र विशेषणानि गुणवाचकानि, सम्भावनापूर्वपदे विशेषणानि नामपदानि। अत्र पुंवद्भावः, पुंवद्रूपं नास्ति। अतः अयोध्यानगरी, काशीनगरी, गीताग्रन्थः इत्येव प्रयोगाः इति स्मर्तव्यम्। द्वितीयं, पुंवद्भावः पुंलिङ्गस्य, पुंलिङ्गात् स्त्रीलिङ्गे यत् परिवर्तितं तस्यैव पुंवद्भावः। नपुंसकलिङ्गशब्दस्य पुंवद्भावः इति नास्ति। यतः पुंलिङ्गस्त्रीलिङ्ग नपुंसकलिङ्गयोः रूपे भेदः न भवति। अन्ततो गत्वा विशेषणं यद् पुंलिङ्गात् स्त्रीलिङ्गे कृतं तत् समासानन्तरं कर्मधारये समासे पुंवद्भावं प्राप्नोति। गुणवाचकविशेषणानि स्थूला, उन्नता, कृश इत्यादि। सम्भावनापूर्वपदकर्मधारये उत्तरपदं नामपदं भवति। अत्र पुंवद्भावः नास्ति इति स्मर्तव्यम्। अयोध्यानगरी,
दुष्यन्तः इति नृपः दुष्यन्तनृपः नारिकेलः इति वृक्षः नारिकेलवृक्षः गीता इति ग्रन्थः गीताग्रन्थः इत्यादीनि उदाहरणानि सन्ति अत्र कस्यापि प्रश्नः अस्ति अवधारणपूर्वपदकर्मधारये संभावनापूर्वपदकर्मधारये कस्यापि समस्या प्रश्नः अस्ति महोदय पुंवद्भावः केवलं विशेषणपूर्वपदकर्मधारय एव आगच्छति वा न महोदय अन्येषु समासेषु अपि अस्ति तत्र पुनः वदिष्यामि सन्दर्भानुसारम् अत्र विशेषणविशेषभावः यत्र अस्ति कर्मधारय तत्र पुंवद्भावः अस्ति अन्यत्रापि अहं पुनः सूचयिष्यामि बहुव्रीहौ अपि अस्ति धन्यवादः तदत्र पुनः वदिष्यामि धन्यवादः मध्यम అంటే अहं किमर्थम् उक्तवान् तत्र दीर्घा रज्जुः इति समासे अस्ति दीर्घरज्जुः इति अभवत् किमर्थम् अभवत् इति प्रश्नः आगच्छति समस्या भवति कुत्र कुत्र ह्रस्वः करणीयः इति समस्या भवति अतः तत्र सः पुंवद्भावः इति विषयः स्पष्टीकृतः अन्यत्र यत्र यत्र पुंवद्भावः भवति तत् पुनः अहं वदिष्यामि महोदय पुंवद्भावः डेफिनेशन् महोदय पुंलिङ्गवत् రూపం భావः అంటే ఆ రూపాన్ని పొందడం దీర్ఘ ఇది స్త్రీలింగపదం किन्तु समासानन्तरं पुंलिङ्गरूपं दीर्घः इति यत् पुंलिङ्गरूपम् अस्ति दीर्घ तत् रूपं प्राप्नोति तत् पुंवद्भावः बालभावः इति एकः शब्दः अस्ति बालभावः इत्युक्ते चिन्नपिल्लाडिलागा मारटं तत् भावः इत्युक्ते आ रूपाన్ని పొందడం इत्यर्थे अस्ति तत् पुंवद्भावः इत्यस्य तदस्ति अन्यः कोऽपि प्रश्नः अस्ति स्पष्टं वा वैष्णवी भगिनी धन्यवादः महोदय पुंलिङ्गము వంటి రూపాన్ని పొందడము ఆ రూపాన్ని పొందుతుంది ఇత్యర్థः अस्तु अग्रे अन्यः कोऽपि प्रश्नः अस्ति कस्यापि प्रष्टुं शक्नुवन्ति सन्धि मध्ये एतत् एव सन्देहम् आगच्छति खलु महोदय सन्धिविषये तद् इदानीं तत् सन्देहं निवृत्तः अभवत् महोदय अस्तु इदानीम् अग्रिमम् अन्तिमं कर्मधारय समासे अन्तिमं मध्यमपदलोपी कर्मधारयः अत्र कतिचन समासविग्रहवाक्येषु त्रीणि पदानि भवन्ति किन्तु समासानन्तरं तत् एकमेव पदं भवति पदद्वयमेव भवति एवमेव कतिचन पदानां वयं विग्रहवाक्यं वक्तुं न शक्नुमः द्विशतम् इति शब्दः अस्ति 200 द्विशतम् इत्यत्र पदद्वयमस्ति यत्र पदद्वयमस्ति तत्र समासः अस्ति इत्येव अर्थः तर्हि समासः चेत् विग्रहवाक्यं वक्तव्यम् अन्यथा न भवति तर्हि 200 इत्यस्य विग्रहवाक्यं कथं वक्तुं शक्नुमः वयम् इत्युक्ते पदद्वयं न भवति अत्र तृतीयमपि पदं भवति द्विगुणितं రెండు సార్లు రెండు ఇంతలు రెండుతో హెచ్చరించడం హెచ్చవేయడం ఇత్యర్థः द्विगुणितं शतं तद्विशतं पञ्चगुणितं शतं पञ्चशतं 12 द्व्यधिकाः 10 రెండు ఎక్కువ 10 इति वदामः चेत् 12 इति वदामः 12 इति वक्तुं कथं विग्रहवाक्यं कथम् इत्युक्ते द्व्यधिकाः 10 రెండు ఎక్కువ కలిగినటువంటి 10 మంది అప్పుడు 12 మంది అవుతారు ఇత్యర్థः अत्र तादृश उदाहरणानि मध्यमपदलोपी कर्मधारयः इति तस्य नाम नाम पूर्वपदम् उत्तरपदं तथैव भवति मध्ये एकं पदं भवति तस्य लोपः भवति समासानन्तरं नाम विग्रहवाक्ये त्रीणि पदानि भवन्ति समासपदे पदद्वयमेव भवति इत्यर्थः अत्र विग्रहवाक्ये पूर्वपदस्य उत्तरपदस्य च मध्ये अन्यदपि पदं दृश्यते किन्तु तत् समस्तपदे नैव दृश्यते यथा छायाबहुलाः वृक्षाः छायावृक्षाः అంటే బాగా దట్టమైనటువంటి నీడనిచ్చేటువంటిది అത്ര బహుళ శబ్దస్య అర్థः ఛాయావృక్షాः यथा आम्रवृक्षः
अन्यवृक्षाः छायावृक्षाः एव भवन्ति అంటే ఎక్కువ నీడనిస్తాయి अन्य लघुलघुवृक्षाः तत्र गन्धवृक्षः अस्ति गन्धपचट्टु तत्र छाया एव न भवति एवम् अन्येपि वृक्षाः भवन्ति तेषां छाया न भवति अधिकछाया येषां वृक्षाणां भवति ते छायावृक्षाः इति वदामः किन्तु छायावृक्षाः इति पदस्य विग्रहवाक्यं किम् इत्युक्ते ఛాయాబహుళాః వృక్షాः బాగా దట్టమైనటువంటి నీడను కలిగిన అలా నీడను ఇచ్చే చెట్లు ఇది తెలుగు భాషాయాం అర్థः తత్ సంస్కృతే వదామः किं మహోదయ ఛాయాబహుళాः వృక్షాः బదులు ఛాయాయుక్తాः వృక్షాः అని కూడా అనొచ్చు छायायुक्तः इत्युक्ते प्रत्येकं वृक्षस्य छाया भवति कस्य वृक्षस्य छाया न भवति सर्वेषां भवति अस्तु महोदय ताडवृक्षस्य कदलीवृक्षस्य अनन्तरं नारिकेलवृक्षस्यापि छाया भवति किन्तु ते छायावृक्षाः न भवन्ति खलु छायावृक्षाः इत्युक्ते यस्य अधः 20-25 जनाः उपवेष्टुं शक्नोति तानेव वयं छायावृक्षाः इति वयं वदामः तस्य विग्रहवाक्यं छायाबहुलाः वृक्षाः इति द्विगुणितं शतं द्व्यधिकाः दश अत्र सर्वत्रापि विग्रहवाक्य अनन्तरं समासे एकं पदं लुप्यते अतः एतस्य नाम मध्यमपदलोपी कर्मधारयः यद्यपि विशेषणोत्तरपदः विशेषणोभयपदः मयूरव्यंसकादिः इति कर्मधारयस्य अन्ये भेदाः सन्ति तथापि ते अत्र न विवृताः बहुव्यापकरूपेण भवति स्मरणे अपि काठिन्यं भवति इति कारणेन विशेषणपूर्वपदकर्मधारयः यथा अस्ति विशेषण उत्तरपदकर्मधारयः अपि अस्ति विशेषण उभयपदकर्मधारयः अपि अस्ति मयूरव्यंसकादिः इति कर्मधारस्य एकः लघुभागः अपि अस्ति तेपि भेदाः समासः इति संस्कृतभारत्याः एकं पुस्तकमस्ति तत्र विस्तृतरूपेण भवन्तः पठितुं शक्नुवन्ति पुस्तकस्य नाम समासः तत्र उदाहरणसहितं भवद्भिः पठितुं शक्यते एतावता कर्मधारयसमासं वयं पठितवन्तः कस्यापि प्रश्नः अस्ति अत्र महोदय विस्तरभयात् पदमस्ति तत्र विग्रहवाक्यं कथं साधयितुं शक्नुमः विस्तरस्य भयः विस्तरस्य अग्रे विस्तरं भविष्यति पुस्तकम् इदानीमेव 200 पुटानि सन्ति तर्हि 400-500 पुटानि भवति सर्वान् विषयान् वयं यदि स्पृशामः तस्य यः भयः अस्ति सः विस्तरभयः तदर्थम् अत्र न स्पृष्टम् धन्यवादः इदानीम् अधस्तनकोष्टके स्थितानि पदानि यथोदाहरणं योजयत अत्र अभ्यासः अस्ति भवन्तः एतत् कृत्वा आगच्छन्तु वयम् अग्रिमकक्षां पठामः एतत् सर्वं भवद्भिः अभ्यासः करणीयः कियत्पर्यन्तम् इत्युक्ते 134 पर्यन्तं कृत्वा आगच्छन्तु कृपया न क्षम्यताम् अत्र नैसमासः एकः अस्ति भवन्तः पठित्वा आगच्छन्तु वयं पुनः पठामः द्विगुसमासः अपि नैसमासः अस्तु अस्तु तर्हि तत् द्वयं त्यजन्तु ओ अत्र द्विगुसमासः आरब्धः एव अस्ति भवतु एतदेकम् अभ्यासं कृत्वा अद्यतनकक्षां समापयामः अधस्तनकोष्टके स्थितानि पदानि यथोदाहरणं योजयेत विशेषणपूर्वपदकर्मधारयः सर्वद्वाराणि इति पदम् अहम् उक्तवान् खलु विशेषणपूर्वपदकर्मधारये विशेषणं सर्वनामपदमपि भवितुमर्हति अत्र सर्वाणि द्वाराणि सर्वद्वाराणि इति समासः विशेषणपूर्वपदकर्मधारयः इदानीं द्वितीयम् उपमानपूर्वपदकर्मधारयः कः अस्ति घनश्यामः घनः इत्युक्ते मेघः मेघः इत्येव समीचीनं घनः अपि मेघः एव उपमान उत्तरपदकर्मधारयः पुरुषव्याघ्रः पुरुषव्याघ्रः सम्यक् अग्रे उपमान उत्तरपदकर्मधारयः समाप्तः खलु अवधारणापूर्वपदकर्मधारयः शीलधनं
अवधारण शीलम् एव धनं सम्यक् मध्यमपदी लोपी समासः देवब्राह्मणः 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 सम्यक् संभावनापूर्वपदकर्मधारयः विन्ध्यपर्वतः इति समीचीनम् उत्तमं तर्हि एतानि कर्मधारयसमासस्य अभ्यासः सम्यक् तर्हि वयं शीलः एव धनं खलु महोदय शीलम् इति शीलमेव धनं धन्यवादः देवब्राह्मणः महोदय देवब्राह्मण इत्यस्य एकवारं विग्रहः देवपूजकः ब्राह्मणः देवपूजकः ब्राह्मणः इति अर्थः देवं यः पूजयति सः ब्राह्मणः अस्ति सः देवपूजकब्राह्मणः इति विग्रहवाक्ये देवब्राह्मणः इति विग्रहवाक्यं भवतु तर्हि अत्र वयं कक्षां समापयामः अग्रिमकक्षायां वयं पुनः पठामः अस्तु अग्रिमकक्षा शनिवासरे भवति श्वः गुरुवासरः शुक्रवासरे दिनद्वयं विरामः अस्ति शुक्रवासरे वयं पुनः क्षम्यतां शनिवासरे वयं पुनः कक्षायां मिलामः शनिवासरे अस्माकं कक्षा भविष्यति अस्तु श्वः नास्ति वा महोदय धन्यवादः शनिवासरे अस्माकं कक्षा धन्यवादः शान्तिमन्त्रेण कक्षां समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः नमो नमः वयं पुनः धन्यवादः महोदय किञ्चित् मध्यमपदलोपि एक किञ्चित् क्लेशम् अनुभवामि किन्तु किमर्थं मध्ये किम् आगच्छति इति किञ्चित् वयं सर्वे अपि आलोचनीयं खलु चिन्तनीयं खलु महोदय अतः एव किञ्चित् चिन्तनीयं महोदय मध्ये किं लुप्तं भवति इति किम् आगच्छति इति कथं वयं जानीमः महोदय तत्र इदानीं माता पृच्छति देवब्राह्मणः इति तदनन्तरम् उदाहरणानि लोके प्रयोगं दृष्ट्वा एव भवति यथा अन्यसमासाः वयं निर्मातुं शक्नुमः मध्यमपदलोपि समासस्य उदाहरणानि लोके प्रसिद्धानि तत्र तत्र सन्ति समास इत्यादि पुस्तकेषु एवम् अन्यग्रन्थेषु दृष्ट्वा एव अस्माभिः ग्रहीतुं शक्यते धन्यवादः सुपब्राह्मणः अपि अहं श्रुतवती महोदय एवम् धन्यवादः अस्तु नमस्कारः नमस्कारः महोदय अस्तु धन्यवादः